एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव अत्र। अत्र प्रश्नं करोति आगमनविधेः प्रयोगः कस्मिन् क्षेत्रे भवति? भाषाशिक्षाक्षेत्रे, इतिहासशिक्षाक्षेत्रे, व्याकरणशिक्षाक्षेत्रे अथवा काव्यशिक्षाक्षेत्रे। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति व्याकरणशिक्षणे इति। भवन्तः यदा व्याकरणं पाठयन्ति तस्मिन् समये पद्धतिद्वयं व्यवहृतं भवति। एकं भवति अत्र उल्लिखितः अस्ति यत् आगमनविधिः इति, अपरमेकं भवति यत् आरोहो इति, क्षम्यतां निगमन इति। एतस्य अन्यनाम एव आरोहो भवति। अन्यमेकं पद्धतिः किमस्ति? निगमन इति। एवं प्रकारेण पद्धतिद्वयं भवति। आगमनविधेयक अन्यनाम भवति यद् भवति आरोहो इति। एतस्य पद्धतेः अन्य एकं नाम भवति आरोहो इति। निगमनपद्धतेः अन्य एकं नाम भवति अवरोहो इति। अवरोहो एतत् तस्य अन्य एकं नाम भवति एव। अतः वक्तुं शक्नुमः एव आगमनविधेः प्रयोगः कस्मिन् क्षेत्रे भवति? व्याकरणशिक्षादाने भवति। भाषाशिक्षणक्षेत्रे कस्य पद्धत्याः प्रयोगं भवति इत्युक्ते भाषाशिक्षणं यदा वयं कुर्मः तस्मिन् समये वयं बह्व्यः पद्धत्यः बहूनां पद्धतीनां प्रयोगं कर्तुं शक्नुमः। यतोहि भाषाक्षेत्रे शब्दरूप व्याकरणम् आगच्छति, गद्य आगच्छति, पद्य आगच्छति। अतः तस्मिन् स्थाने वयं सर्वेषां पद्धतीनां प्रयोगं कर्तुं शक्नुमः एव। किन्तु काव्यशिक्षणे इति प्रश्नं करोति चेत् काव्यशिक्षणक्षेत्रे अन्वयपद्धत्याः प्रयोगं भवति एव। काव्यशिक्षादानक्षेत्रे कस्याः पद्धत्याः प्रयोगः भवति इत्युक्ते अन्वयपद्धत्याः प्रयोगः भवति। तद्वदेव परवर्तिप्रश्नं प्रति गच्छामः। मूल्याङ्कनं कतिविधं? प्रश्नम् अस्ति अत्र मूल्याङ्कनसम्पर्के एव मूल्याङ्कनं कतिविधम् अस्ति इति प्रश्नं करोति एव। त्रिविधम्, एकविधं, द्विविधं, चतुर्विधं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मूल्याङ्कनं यद् अस्ति तत् कतिविधं भवति? मूल्याङ्कनं पुनश्च परीक्षणम्, एतत् शब्दद्वयं भवन्तः नैकवारम् अपि तत्र यद् अस्माकं मनोविज्ञानम् अस्ति तत्र भवन्तः पठितुं शक्नुवन्ति। वारं वारम् अपि शब्दयोः प्रयोगोऽपि तत्र भवति एव। मूल्याङ्कनं कतिविधम् इत्युक्ते मूल्याङ्कनं भवति द्विविधं। यथा वयं जनानां मूल्याङ्कनं कुर्मः, कदाचित् अकस्मात् मिलामः चेत् तस्य जनस्य मूल्याङ्कनं कुर्मः, सः जनः कीदृशः अस्ति। यथा मित्राणां मूल्याङ्कनं कुर्मः, कदाचित् नाम गोष्ठीकृत्वा उपविशामः, तत्र चर्चां कुर्मः, कः शिक्षकः कथं पाठयति, कस्य चरित्रं कीदृशमस्ति। एतेषु विषयेषु यदा वयं चर्चां कुर्मः तदेव भवति मूल्याङ्कनं। तथैव छात्राणामपि मूल्याङ्कनं भवति शिक्षाक्षेत्रे। तद् मूल्याङ्कनं कतिविधम् इति अत्र प्रश्नं करोति। पश्यामः चेत् तत्र समुचितम् उत्तरं भवति एव मूल्याङ्कनं भवति द्विविधमेव। अवगच्छन्तु, मूल्याङ्कनं भवति द्विविधम् इति। एकं भवति आन्तरिकमूल्याङ्कनम्, अन्यमेकमस्ति बहिर्मूल्याङ्कनमेव। एवं प्रकारेण मूल्याङ्कनं द्विविधं भवति। प्रारम्भिकसमये आन्तरिकमूल्याङ्कनं भवति, द्वितीये आगच्छति बहिर्मूल्याङ्कनम् इति। एवं प्रकारेण मूल्याङ्कनं द्वयं भवति एव। स्मरणे एतत् सर्वं स्थापयन्तु। कदाचित् प्रश्नः अपि भवितुम् अर्हति। एकम् आन्तरिकमूल्याङ्कनम् अस्ति, अन्यमेकं मूल्याङ्कनं किमस्ति, एवं प्रकारेण प्रश्नः भवितुम् अर्हति। अतः एतत् सर्वं स्मरणे स्थापयन्तु एव। परवर्तिप्रश्नं प्रति गच्छामः एव। तृतीयप्रश्नः अस्ति, परम्परागतसहायक उपकरणम् अस्ति। सहायक उपकरणसम्पर्के आगच्छति। ह्यः अपि अहम् उक्तवान् उपकरणानां सम्पर्के। उपकरणानि त्रिविधानि भवन्ति। शिक्षाक्षेत्रे यानि यानि उपकरणानि अस्माकं वर्तन्ते तानि उपकरणानि त्रिविधानि भवन्ति। प्रारम्भिकसमये कः अस्ति इत्युक्ते दृश्योपकरणानि, पुनश्च श्रव्योपकरणानि, अनन्तरम् अस्ति दृश्यश्रव्योपकरणानि। एवं प्रकारेण त्रिविधानि उपकरणानि सन्ति। पुनश्च एकवारं वदामि, प्रारम्भिकसमये कः अस्ति? दृश्योपकरणानि, दृश्य इति केवलं लिखामि, दृ इति लिखामि। अनन्तरमस्ति श्रव्योपकरणानि, पुनश्च अस्ति दृश्यश्रव्य। एवं प्रकारेण उपकरणत्रयं भवति अस्माकं। दृश्योपकरणं, श्रव्योपकरणं, दृश्यश्रव्योपकरणम्। एवं प्रकारेण अस्माकम् उपकरणं त्रिविधं भवति। अत्र प्रश्नं करोति परम्परागतसहायक उपकरणं कः अस्ति? परम्परानुगुणं सहायक उपकरणम्। अत्र पश्यन्तु, उपकरणं त्रिविधम् अस्ति। परम्पराकाले अपि आसीत्। परम्पराकाले इत्युक्ते तस्मिन् समये केवलं दृश्य उपकरणानि एव आसन्। तस्मिन् समये श्रव्योपकरणानाम् अभावः आसीत्। तथा श्रव्य पुनश्च दृश्यश्रव्योपकरणेषु सः न भवति। अतः आकाशवाणी न भवति, मानचित्रमपि तस्मिन् समये न आसीत्। दृश्यश्रव्योपकरणं भवति दूरदर्शनं, दूरदर्शनमपि न आसीत्। अतः परम्परागतसहायकोपकरणं कः भवति? श्यामपट्टः एव भवति। अस्माकं परम्परागतेषु एव बहु पूर्वेषु बहु प्राक् एव अस्माकं येन उपकरणेन एव अस्माकं शिक्षाव्यवस्था प्रचलति स्म, येन उपकरणेन एव शिक्षकः छात्रान् बोधयन्तः आसन्, स तद् उपकरणं वर्तते श्यामपट्टः इति। श्यामपट्टस्य सदुपयोगेन एव नाम प्राचीनकाले बहु सम्यक् रूपेण छात्राणां पठनं पाठनं भवति स्म। अतः अत्र सम्यक् विकल्पः अस्ति श्यामपट्ट इति। परवर्तिप्रश्नं प्रति गच्छामः। स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः किं करोति? शिक्षकः स्वस्य चिन्तनं, स्वस्य अनुभूतिं छात्राणां यथा कथञ्चिदपि बोधगम्य भविष्यति। तदर्थम् एकः शिक्षकः किं करोति? विभिन्नप्रश्नान् पृच्छेत्, पुनश्च उदाहरणदृष्टान्तो आदिकम् अनुसरेत्, वरिष्ठछात्रैः वाचयेत्, कठिनशब्दान् अवलम्ब्य पाठयेत्। नाम एकं कठिनविषयः अस्ति, तं विषयं सः शिक्षकः छात्रान् बोधगम्य कर्तुम् इच्छति। यथा इदानीं साम्प्रतिकसमये किम् अस्ति एव, ज्ञानवापि मस्जिद् अस्ति, अथवा एतत्तु बहु कष्टं विषयं भवति। CAA इति नाम कियत् दिनात् पूर्वमेव भारते चर्चितः आसीत् CAA इति, अथवा 370, एतत् सर्वं भारते चर्चायाः विषयः आसीत्। एतद् विषयं सः शिक्षकः किं करोति? छात्रान् बोधयितुम् इच्छति। तदर्थं सः किं करिष्यति इति प्रश्नं करोति। तदर्थं किं वा सः छात्रान् प्रश्नान् पृच्छेत् वा? प्रश्नान् पृच्छति चेत् छात्राणां समस्या समाधानं भवितुम् अर्हति वा? वरिष्ठछात्राः ये ज्येष्ठछात्राः सन्ति तान् वाचयति वा? तृतीयविकल्पः न। कठिनशब्दान् अवलम्ब्य पाठयति तेन छात्राणां बोधगम्यं भविष्यति वा? न। तर्हि किं करणीयं तस्मिन् स्थाने? यदि कष्टविषयः अस्ति तर्हि छात्राणां बोधगम्य करणीयम् अस्ति चेत् तदर्थं किं करणीयम् अस्माकम्? एकः उत्तमशिक्षकः उदाहरणदृष्टान्त इत्यादि दत्त्वा एव छात्राणां संशयस्य एव निवारणं करणीयमेव। उदाहरणदृष्टान्त आदिकम् अनुसरेत् येन छात्राणां संशयस्य निवारणं भवेत्। सः अपि स्वस्य चिन्तनमपि छात्रेषु अपि व्यवहारेषु अपि दास्यति एव। परवर्तिप्रश्नः अस्ति एव, छात्रहितसम्पादने कस्य अधिकं महत्त्वम् अस्ति? प्रश्नः भवति छात्रहितसम्पादने कस्य अधिकं महत्त्वं भवति? छात्राणां हितं मङ्गलं सम्पादनार्थं कस्य अधिकम्, एतेषु चतुर्षु विकल्पेषु कस्य महत्त्वं किञ्चित् अधिकं भवति? विद्यालयस्य, पाठ्यपुस्तकस्य, योग्यशिक्षकस्य, धनिकस्य। अत्यन्तसरलः प्रश्नः अस्ति एव, वक्तुं शक्नुमः अत्र किम् एव नाम छात्रहितसम्पादनार्थं कस्य अधिकं महत्त्वं भवति इत्युक्ते एकयोग्यशिक्षकस्य। यदि योग्यशिक्षकः भवति चेत् विद्यालये कीदृशः अपि भवतु, सः वनविद्यालयः अपि भवतु, तत्रापि समस्या न भवति। पाठ्यपुस्तकं भवतु अथवा न भवतु, यदि योग्यशिक्षकः अस्ति चेत् सः तमपि पाठयितुम् अर्हति एव। योग्यशिक्षकः अस्ति चेत् धनस्य अपि आवश्यकता न भवति। अतः समुचितविकल्पः अत्र भवति योग्यशिक्षकस्य इति। परवर्तिप्रश्नं प्रति गच्छामः। षष्ठप्रश्नः अस्ति, विचारसम्प्रेषणे प्रमुख उपायो अस्ति। स्वस्य विचार नाम सम्प्रेषणं, सम्प्रेषणम् इति शब्दस्य अर्थम् अवगच्छन्तु, प्रसारणम् इति। नाम मम समीपे यद् विचारम् अस्ति अथवा मम समीपे यद् विचारः भवति तं विचारं यदि अहं भवतां पुरस्तात् स्थापयितुम् इच्छामि तदेव भवति किं सम्प्रेषणम्। अहं यद् ज्ञानं भवतः कृते दत्तवान् तदेव भवति सम्प्रेषणम् इति। विचारसम्प्रेषणक्षेत्रे प्रमुख उपायो अस्ति दृश्यश्रव्योपकरणानि, पुस्तकम्, उच्चैकथनं, मधुरा सरला च भाषा। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति मधुरा सरला भाषा। सरला भाषा अथवा मधुरा भाषायाः यदि वयं प्रयोगं कुर्मः तर्हि तस्मिन् स्थाने किं भवितुम् अर्हति, वयं विचारस्य सम्प्रेषणम् अपि कर्तुं शक्नुमः एव। विचारसम्प्रेषणे प्रमुख उपायः कः भवति? मधुरा सरला च भाषा। मधुरभाषायाः यदि वयं प्रयोगं कुर्मः, सरलभाषायाः अपि यदि वयं प्रयोगं कुर्मः तर्हि वयम् अस्माकं विचारं सर्वेषां समीपे उपस्थापयितुं शक्नुमः एव। यथा भवन्तः अपि पश्यन्ति एव, बहु जनाः नाम तत्र यूट्यूब् मध्ये इदानीं शिक्षाशास्त्रमितं पाठयन्ति, किन्तु संस्कृतेन अत्र भवति यतः बहवः जनाः अत्र पश्यन्ति। तस्य कारणं किमस्ति? सरला संस्कृतभाषा अस्ति। अतः वक्तुं शक्नुमः विचारसम्प्रेषणार्थं प्रमुख उपायः कः भवति? मधुरा सरला च भाषा इति। परवर्तिप्रश्नं प्रति गच्छामः। प्रश्नं भवति, कक्षायाम् अध्यापनसमये शिक्षकः कुत्र अवधानं दद्युः? एकः शिक्षकः अस्ति, यदा सः कक्षायां पाठयति तस्मिन् समये तस्य ध्यानं कुत्र भवेत्? विषयेषु, प्रथमविकल्पः अस्ति विषयेषु इति, द्वितीयविकल्पः अस्ति स्वकार्येषु, तृतीयविकल्पः मन्दबुद्धिछात्रेषु, चतुर्थविकल्पः सर्वेषु अपि छात्रेषु। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति कक्षायां पाठनसमये एकस्य शिक्षकस्य ध्यानं सर्वत्र भवेत्। नाम केवलं सः पुस्तकं प्रति ध्यानं, केवलं विषयेषु ध्यानं न ददाति, सः सर्वत्र पश्यति। विषयेषु केवलं पश्यति चेत् तत्र ये खलु दुर्बलाः छात्राः सन्ति, केचन दुष्टछात्राः सन्ति, मन्दबुद्धियुक्ताः छात्राः भवन्ति, ते अत्यधिकं दुष्टाः भवन्ति। अतः विषयेषु न, स्वकार्येषु अपि न, मन्दबुद्धिछात्रेषु न, सर्वेषु क्षेत्रेषु तस्य ध्यानं भवेत् एव। अतः कक्षायां यदा वयं पाठयामः, कक्षायां यदा शिक्षकः पाठयति तस्मिन् समये तस्य ध्यानं सर्वेषु अपि छात्रेषु भवेत्। अतः समुचितविकल्पः अत्र चतुर्थमेव भवति, सर्वेषु अपि छात्रेषु, सर्वेषु क्षेत्रेषु, विषयेषु ध्यानं भवेत्, स्वकार्येषु भवेत्, मन्दबुद्धिछात्रेषु भवेत्, पुनश्च सर्वेषु अपि छात्रेषु भवेत्। यदि तस्य ध्यानं यदि सर्वेषु छात्रेषु भवति, सर्वे छात्राः यदि विषयं सम्यक् रूपेण पश्यन्ति चेत् कक्षा समीचीनरूपेण चलति एव। परवर्ति प्रश्नः अस्ति, छात्रं कं गुणं वीक्ष्य अध्यापकं सन्मामयन्ति। छात्रः कं गुणं वीक्ष्य, एकः छात्रः शिक्षकस्य कं गुणं वीक्ष्य सः किं करोति, शिक्षकमेव सम्मानं प्रदानं करोति। समयपालनं, निष्पक्षव्यवहारः, कर्तव्यनिष्ठा, सर्वदा क्रीडार्थं यः प्रेषयति। पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति। प्रायः चत्वारः विकल्पाः समीचीनाः एव सन्ति, कुत्रापि अशुद्धम् अस्ति इति अपि भवन्तः वक्तुं न शक्नुवन्ति एव। छात्रः शिक्षकस्य कं गुणं पश्यति, यं गुणं दृष्ट्वा सः चिन्तयति एषः अध्यापकः उत्तमः इति। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति निष्पक्षव्यवहारः। एकस्य शिक्षकस्य उत्तमगुणः भवेत् एव, सः सर्वेषु छात्रेषु समीचीनरूपेण सम्यक्तया सर्वेषु छात्रेषु अपि समानरूपेण अपि व्यवहारं कर्तव्यं। यदि सः सर्वेषु छात्रेषु समानरूपेण यदि व्यवहरति तर्हि सर्वे छात्राः अपि तं समुचितरूपेण सम्मानम् अपि प्रयच्छन्ति। अतः शिक्षकस्य नाम गुणं कीदृशं भवेत्, सः समयस्य पालनं करणीयं, तस्य कर्तव्यनिष्ठा भवेत्, तथापि सर्वेषु विषयेषु महत्त्वपूर्णं विषयं भवति निष्पक्षव्यवहारः। यदि एकः बालकः अत्यन्त गौरवर्णः अस्ति, अतः तस्य कृते किञ्चित् किं नाम कोमलमति बालकः अस्ति, अतः तस्य कृते किञ्चित् सामान्यरूपेण व्यवहारः, किन्तु कश्चन छात्रः अत्यन्त क्रोधितः अस्ति अथवा अत्यन्त कृष्णवर्णः अस्ति, अतः तस्य कृते रुक्षव्यवहारः, एतादृशव्यवहारः न करणीयः। सर्वेषु छात्रेषु समानरूपेण एव पालनीयमेव। परवर्ति प्रश्नं प्रति गच्छामः। नवमः प्रश्नः अस्ति, कक्षायां समीचीनवातावरणं कदा निर्मितम्? कक्षायाम् एकस्य समीचीनवातावरणस्य निर्माणं कदा भवति? यदा छात्रः शिक्षकेभ्यः बिभेति। यदा छात्रः किं करोति, शिक्षकेभ्यः बिभेति, भयं करोति तस्मिन् समये। यदा शिक्षकाः सम्यक् पाठयन्ति, यदा शिक्षकः किं करोति, सम्यक् रूपेण पाठयति तस्मिन् समये वा। यदा छात्राः शान्ताः भवन्ति, यदा छात्राः अत्यन्तशान्तरूपेण तिष्ठन्ति तस्मिन् समये वा। यदा छात्राः स्वतन्त्रः भवन्ति अथवा छात्राः यदि स्वतन्त्ररूपेण भवन्ति तस्मिन् समये। कक्षायाः वातावरणं कस्मिन् समये समुचितं भवति? वातावरणं समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र किं भवितुम् अर्हति समुचित उत्तरं? कक्षायाः वातावरणं कदा सम्यक् भवितुम् अर्हति? अत्यन्तं महत्त्वपूर्णं प्रश्नमपि भवति। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एककक्षायाः वातावरणं यदा शिक्षकः सम्यक् रूपेण पाठयन्ति, एकः शिक्षकः यदा सम्यक् रूपेण पाठयति तस्मिन् समये एव किं भवति, कक्षायाः वातावरणं समीचीनं भवति। इत्युक्ते शिक्षकः यदि सम्यक् रूपेण पाठयति चेत् छात्राः तं सम्मानं कुर्वन्ति, छात्राः अपि शान्ताः भवन्ति, छात्राः अपि स्वतन्त्ररूपेण अपि तस्य अवगमनम् अभवत्, अतः अग्रिमकाले अपि ते स्वतन्त्ररूपेण अपि स्वयं पठन्ति। अतः यदा शिक्षकः सम्यक् रूपेण पाठयति तदा एव छात्राः कक्षायां शान्ताः भवन्ति एव। अध्यापकः कीदृशः भवेत्? राजनीतिज्ञः, स्वार्थसम्पादकः, सामान्यकर्मचारी, ज्ञानवान्। एकस्य अध्यापकस्य गुणः कीदृशः भवेत्? अत्यन्तं महत्त्वपूर्णप्रश्नं भवति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एकस्य अध्यापकस्य गुणः सर्वदा ज्ञानवान् भवेत् एव। सः यदि ज्ञानवान् अस्ति चेत् तं छात्राः बहु सम्यक् रूपेण सम्मानं कुर्वन्ति एव। तद्वदेव परवर्ति प्रश्नः अस्ति, शिक्षायाः मुख्यं कार्यं किम्? शिक्षायाः मुख्यं कार्यं किं भवेत्? उपाधिप्रदानम्, अग्रिमकक्षाप्रवेशः, चरित्रनिर्माणं, न किमपि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षायाः मुख्यं कार्यं किं भवेत् इति पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति चरित्रनिर्माणम्। अस्माकं शिक्षायाः मुख्यम् उद्देश्यं किं भवेत्? सर्वदा चरित्रनिर्माणम्। एकस्य उत्तमचरित्रवान् नागरिकः कथमपि कथञ्चित् अपि स भवेत्, तत्रैव अस्माकं सर्वदा ध्यानं भवेत्। अतः शिक्षायाः मुख्यं कार्यं किं? चरित्रनिर्माणं भवेत् एव। परवर्ति प्रश्नं प्रति गच्छामः। शिक्षायाः प्रमुखम् अङ्गः किं? शिक्षायाः प्रमुखः अङ्गः कः भवति? अत्यन्तं महत्त्वपूर्णप्रश्नं भवति एव। पाठ्यक्रमः, धनं, विद्यार्थी, विद्यालयः, चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षायाः प्रमुख अङ्गः किम्? पश्यामः चेत् तत्र समीचीनं विकल्पं भवति विद्यार्थी इति। शिक्षायाः प्रमुखम् अङ्गं भवति विद्यार्थी एव। यदि विद्यार्थी नास्ति चेत् शिक्षा कथं वा अग्रे गन्तुम् अर्हति एव। अतः समीचीनविकल्पः अत्र भवति विद्यार्थी इति। विद्यार्थी एव शिक्षायाः प्रमुख अङ्गमेव भवति एव। तद्वदेव परवर्ति प्रश्नं प्रति गच्छामः। सः आदर्शशिक्षकः भवितुं सम्भवति यस्य धनमस्ति, शिक्षणे रुचिः अस्ति, उपाधयः सन्ति, प्रतिष्ठा सन्ति। पश्यामः चेत् अत्रापि तथैव तद्वदेव समीचीनम् उत्तरं भवति आदर्शशिक्षकः भवितुम् अर्हति। यस्य समीपे अधिकं धनं भवति चेत् सः कदाचित् आदर्शशिक्षकः भवितुम् अर्हति वा? तद्वद् भवति चेत् इदानीम् अम्बानी अथवा अडानी एव उत्तमशिक्षकः आदर्शशिक्षकः भवेत् एव, तत्तु नास्ति एव। शिक्षणे रुचिः यस्य अस्ति, यस्य रुचिः शिक्षाक्षेत्रे अस्ति, सः एव उत्तमः शिक्षकः भवितुम् अर्हति। यस्य शिक्षणक्षेत्रे अथवा पाठ्यदानक्षेत्रे रुचिः भवति सः एव उत्तमशिक्षकः भवितुम् अर्हति। यदि अधिकाधिक उपाधयः सन्ति चेत् सः अपि कदाचित् शिक्षकः भवितुं न अर्हति। प्रतिष्ठा समाजे यदि प्रतिष्ठा भवति चेत् सः अपि शिक्षकः भवितुं न अर्हति। अतः प्रकृतपक्षे शिक्षकः कः भवितुम् अर्हति? यस्य शिक्षणे रुचिः अस्ति, यः सम्यक् रूपेण छात्रान् पाठयितुं जानाति, यः न्यूनवेतनेनापि सम्यक् रूपेण कार्यं करोति, सः एव उत्तमशिक्षकः भवितुम् अर्हति। यस्य रुचिः एव शिक्षणम् अस्ति सः एव किम् आदर्शशिक्षकः भवितुम् अर्हति। परवर्ति प्रश्नः अस्ति, अनुशासनहीनतायाः कारणानि कानि भवन्ति? अनुशासनहीनतायाः कारणानि कानि भवन्ति? दूषिता सामाजिकव्यवस्था, दूषिता शिक्षापद्धतिः, हीना आर्थिकदशा, एतानि सर्वाणि। अनुशासनस्य प्रमुखं कारणं किम् अत्र प्रश्नं करोति एव। पश्यन्तु अत्र समीचीनं विकल्पं भवन्ति एतानि सर्वाणि इति। यदा कदा भवन्तः एतादृशविकल्पं पश्यन्ति चतुर्थे एव एतानि सर्वाणि इति, तस्मिन् समये निश्चयेनैव तत्र चतुर्थविकल्पे एव चयनं कुर्वन्तु। अनुशासनस्य प्रमुखं कारणं किं भवति? यदि सामाजिकव्यवस्था सम्यक् नास्ति चेत् छात्राः अनुशासिताः न भवन्ति, नाम तत्र ते दुष्टाः भवन्ति, विशृङ्खलिताः भवन्ति। दूषितशिक्षणव्यवस्था अस्ति, दूषिता शिक्षापद्धतिः अस्ति, तस्मिन् स्थाने अपि छात्राः किं भवन्ति? अनुशासनहीनाः भवन्ति, तत्रापि विशृङ्खलिताः भवन्ति यदि शिक्षापद्धतिः सम्यक् नास्ति चेत्। हीना आर्थिकदशा, परिवारस्य आर्थिकदशा अपि यदि सम्यक् नास्ति चेत् तस्मिन् स्थाने अपि सः बालः किं करोति? अत्र तत्र भ्रमति, सम्यक् रूपेण अपि जनानां वार्तामपि न शृणोति। अतः तत्र किं भवति? सः अपि किं भवति? तस्मिन् स्थाने अपि सः किं विशृङ्खलितः भवति। अतः समुचितविकल्पः अत्र भवति एतानि सर्वाणि इति। अनुशासनहीनतायाः नाम कारणानि यदि वयं पश्यामः चेत् तत्र भवति दूषितसामाजिकव्यवस्था, पुनश्च दूषितशिक्षणपद्धतिः, हीन आर्थिकदशा, पुनश्च अन्येपि विकल्पाः सन्ति एव, अन्येपि कारणानि भवितुम् अर्हन्ति। अतः एतानि सर्वाणि एव किं भवति? अस्माकं अनुशासनहीनतायाः कारणानि भवन्ति। परवर्ति प्रश्नं प्रति गच्छामः। शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति इति सिद्धान्तः भवते कथं रोचते? वस्तुनिष्ठ इत्युक्ते आब्जेक्टिव् टैप्, यद् वयं भवन्तः इदानीं परीक्षासु लिखन्ति तदेव अस्ति आब्जेक्टिव् टैप् इति। शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलम् अस्ति इति सिद्धान्तः भवते कथं रोचते? असत्यं, सत्यम्, अव्याप्तम्, अपर्याप्तम्। अत्र पश्यन्ति चेत् सम्यक् उत्तरं भवति शिक्षणे वस्तुनिष्ठ इत्युक्ते एतादृश मल्टिपल् चाय्स् नाम वस्तुनिष्ठपरीक्षाद्वारा छात्राणां मूल्याङ्कनं सम्यक् रूपेण भवति। परीक्षणमपि द्विविधम् अस्ति, तस्मिन् विषये न वदामि, सङ्क्षेपेण एव वदामि। किं भवति? एकमस्ति लिखितम्, अन्यमेकं भवति मौखिकं। लिखितमध्येपि द्विविधं भवति, दीर्घोत्तरमूलकं पुनश्च वस्तुनिष्ठ। वस्तुनिष्ठपरीक्षाद्वारा किं भवति? छात्रः सम्पूर्णविषयं पठति एव, प्रत्येक अंशमपि पश्यति। अतः समुचितविकल्पम् अत्र भवति सत्यम् इति। शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलम् अस्ति इति सिद्धान्तः सत्यं भवति एव। यतः भवन्तः इदानीं परीक्षां दत्तवन्तः, दिनद्वयाभ्यन्तरे तस्य परिणामपि उद्घोषितः भविष्यति एव। अतः अयं विकल्पः शुद्धं भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। क्षम्यताम्, अत्र षोडशप्रश्नः विलुप्तः मन्ये जातः एव। अस्तु, षोडशप्रश्नः अस्ति किन्तु तस्य क्रमाङ्कः 17 भवति एव। यदि कक्ष्यायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? यदि कश्चन छात्रः अस्ति उत्तरं वक्तुम् असमर्थः भवति, तस्मिन् स्थाने एकस्य शिक्षकरूपेण भवतः दायित्वं किम्? स्वयम् उत्तरेत्, छात्रस्य शारीरिकदण्डं स्यात्, छात्रस्य अनुत्तरकारणं ज्ञातुं यतेत्, अन्यान् छात्रान् उत्तरयितुम् आदेशेत्। एकवारं स्वयं चिन्तयन्तु, यदा भवन्तः अपि लघुबालाः आसन्, शिशवः आसन्, तस्मिन् समये भवतः कृते एकः प्रश्नः आसीत्। प्रश्नस्य उत्तरं यदा भवन्तः न दत्तवन्तः तस्मिन् समये शिक्षकः किं कुर्वन् आसीत्? शिक्षकः स्वयम् उत्तरम् अवदत् वा? भवान् उत्तरं वक्तुम् असमर्थः आसीत् अतः भवतः कृते दण्डं दत्तवान् वा? अथवा अनुत्तरस्य कारणं भवान् किमर्थम् उत्तरं न दत्तवान् तद् कारणं ज्ञातुं प्रयासम् अकरोत् वा? अथवा साक्षात् भवान् उत्तरं वक्तुम् असमर्थः आसीत् ततः अन्यान् छात्रान् सः साक्षात् पृष्टवान् एव। समीचीनविकल्पः अत्र किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् वयमपि कक्षासु पश्यामः यदि छात्रः उत्तरं न वदति चेत् शिक्षकः तस्मिन् स्थाने स्वयम् उत्तरं वदति, किन्तु अयं विकल्पः न भवति। सम्यक् एव। छात्रस्य शारीरिकदण्डं स्यात् इति छात्रः उत्तरं वक्तुं न अर्हति, शिक्षकः दण्डं स्वीकृत्य क्षिप्रगत्या एव ताडयति एव, अयं विकल्पः न भवति, न ताडनीयमपि छात्रान्। छात्रस्य अनुत्तरस्य कारणं ज्ञातव्यं। शिक्षकदृष्ट्या भवतः सर्वदा उत्तरदायित्वं भवति। यदि छात्रः उत्तरं वक्तुम् असमर्थः चेत् तस्य अनुत्तरस्य कारणं किम् अस्ति तद् ज्ञातव्यमेव। अतः सम्यक् विकल्पः एतदेव भवति। अन्यान् छात्रं यदि छात्रः न वदति चेत् अन्यं छात्रं पृच्छति चेत् एतस्य छात्रस्य सम्मानहानिः भवति, अतः अयं विकल्पः शुद्धं न भवति। अतः सम्यक् उत्तरं किमस्ति? छात्रः किमर्थं न उत्तरम् अवदत् तस्य कारणं सर्वदा ज्ञातव्यमेव। परवर्ति प्रश्नः अस्ति, समाजे अध्यापकस्य स्थितिः कीदृशी स्यात्? सामान्यजनवत्, प्रशासकवत्, आदर्शपुरुषवत्, नेतृत्ववत्। अत्र पश्यामः चेत् समुचितविकल्पः भवति। समाजे अध्यापकस्य स्थितिः कीदृशी स्यात्? आदर्शपुरुषवत्। सः तस्य स्थितिः एतादृशी भवेत् यथा सः एकः उत्तमपुरुषः अस्ति, उत्तमनागरिकः अस्ति, तस्य स्थितिः तथा तद्वदेव भवेत् एव। सामान्यजनवत् भवति चेदपि जनाः न पृच्छन्ति, प्रशासकः यथा शासनं करोति तथा यदि करोति चेदपि समस्या भवति। अतः समुचितविकल्पः अत्र किं भवति? आदर्शपुरुषवत्। यदि आदर्शपुरुषवत् सः अस्ति चेत् तस्मै सर्वे अपि सम्मानं कुर्वन्ति एव। अतः सम्यक् विकल्पः अत्र आदर्शपुरुषः इति। परवर्ति प्रश्नः अस्ति, अध्यापकस्य वास्तविकं कार्यं किं स्यात्? अध्यापकस्य वास्तविकं कार्यं किं स्यात्? परीक्षासु छात्राणाम् उत्तराणां केवलं मूल्याङ्कनं, शिक्षकम् आक्रहरणं, शिक्षक अङ्कहरणं, छात्राणाम् अनुशासनहीनतायाः नियन्त्रणं, छात्रगतप्रतिभायाः यथासाध्यं विकाससम्पादनम्। एकस्य अध्यापकस्य वास्तविकं कार्यं किं भवेत्? पश्यन्ति चेत् तत्र समुचितम् उत्तरं भवति छात्रगतप्रतिभायाः यथासाध्यं विकाससम्पादनम्। अध्यापकस्य वास्तविकं कार्यं किं भवेत्? छात्रस्य प्रतिभायाः यथासम्भवं विकासाय सः यदि प्रयत्नं करोति चेत् तदेव सम्यक् भवति एव। यदि परीक्षासु केवलं सम्यक् रूपेण अङ्कान् प्रदानं करोति चेदपि न भवति, केवलम् अङ्कप्रदानद्वारा अपि छात्रस्य लाभः न भवति। अतः शिक्षकस्य अध्यापकस्य वास्तविकं कार्यं किं भवति? छात्रगतप्रतिभायाः यथासाध्यं विकाससम्पादनं। छात्रस्य यथाशक्यं तस्य विकासं भविष्यत्, तदर्थं सः सर्वदा प्रयासं करोति चेत् उत्तमः एव। शिक्षकेन प्रत्येकछात्रेण सह कथं व्यवहर्तव्यम्? एकः शिक्षकः प्रत्येकछात्रः सह कथं व्यवहारं करणीयं? समत्वेन, व्यक्तित्वेन, मित्रवत् अथवा सम्बन्धः न स्थापनीयः। शिक्षकः छात्रैः सह कथं व्यवहारं करणीयम् इत्युक्ते सम्यक् विकल्पः अत्र भवति व्यक्तित्वेन इति। व्यक्तित्ववत् एव, सम्यक् रूपेण, व्यक्तिगतरूपेण, उत्तमव्यक्तिरूपेण एव तस्य नाम छात्रैः सह एव व्यवहारः करणीयः एव। मित्रवत् करोति चेत् समस्या भवति एव। छात्राः अत्यन्तं मित्रकूलाः भवन्ति, अनन्तरं समस्या भवति एव। व्यक्तिगतरूपेण नाम वैयक्तिकरूपेण अपि तत्र सर्वैः छात्रैः सह एकाकी एव गत्वा मिलति, अनेन अन्येऽपि छात्राः नाम एतस्मिन् विषये न जानाति, अतः व्यक्तिगतरूपेण वैयक्तिकरूपेण एव छात्रैः सह मेलनीयमेव। परवर्तिप्रश्नं प्रति गच्छामः। भवतः मते शिक्षा कस्य क्षेत्रस्य समस्या सर्वत्र महत्त्वपूर्णा? अत्र वयं पश्यामः एव शिक्षाक्षेत्रे समस्या भवति इति सर्वे वदन्ति, किन्तु कस्मिन् क्षेत्रे समस्या अस्ति इति कोऽपि न वक्तुम् अर्हति। अतः शिक्षायाः कस्मिन् क्षेत्रे समस्या सर्वाधिक महत्त्वपूर्णा भवति? प्राथमिक, उच्चशिक्षा, माध्यमिक, तकनीक। पश्यामः चेत् समीचीनम् उत्तरं भवति नाम शिक्षायाः सर्वत्र महत्त्वपूर्णा समस्या भवति एव प्राथमिकक्षेत्रे। यदि लघुबालः यदि कक्षा प्रथमीतः पञ्चमी पर्यन्तं सम्यक् रूपेण न अधीतवान् तर्हि षष्ठीतः अष्टमी पर्यन्तं कथं पठितुं सः अर्हति? यतोहि सः षष्ठीतः अष्टमीकक्षापर्यन्तम् अपि तस्य ज्ञानं सम्यक् नास्ति, तर्हि सः नवमीतः द्वादशीकक्षापर्यन्तं कथं पठिष्यति? अतः सर्वाधिक अधिकमहत्त्वपूर्ण समस्यायुक्तस्थानम् अस्ति एव प्राथमिक। यदि प्राथमिकस्तरं यदि सम्यक् भवति चेत् तस्य सम्पूर्णशिक्षाक्षेत्रं सम्यक् भवति। अतः शिक्षाक्षेत्रे समस्या सर्वत्र किं भवति? समस्यापूर्णस्थानं भवति प्राथमिकशिक्षाक्षेत्रम्। अतः सर्वदा सर्वकारः प्राथमिकशिक्षाक्षेत्रे अधिकं ध्यानं ददाति। परवर्तिप्रश्नं प्रति गच्छामः। शिक्षा अनिवार्या भवति सर्वाङ्गीणविकासाय, राष्ट्रप्रगतये, संस्कृत्युत्थानाय, एतेभ्यः सर्वेभ्यः। पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति एतेभ्यः सर्वेभ्यः इति। यतोहि अत्र भवन्तः पश्यन्तु किमस्ति सर्वाङ्गीणविकासे छात्रस्य सर्वाङ्गीणविकासः शिक्षया साकमेव संश्लिष्टः अस्ति। राष्ट्रस्य प्रगतिनिमित्तम् अपि शिक्षा अत्यन्त अनिवार्यं भवति एव। संस्कृत्याः उत्थानाय अपि शिक्षा अनिवार्यं भवति। अतः एतेभ्यः सर्वेभ्यः अत्र समीचीनम् उत्तरं भवति एव। सर्वाङ्गीणविकासाय शिक्षा अनिवार्या अस्ति, राष्ट्रप्रगत्यार्थमपि शिक्षा अनिवार्या अस्ति, संस्कृति उत्थानाय अपि शिक्षा अनिवार्या भवति एव। अतः समुचितविकल्पः अत्र भवति एतेभ्यः सर्वेभ्यः इति। परवर्ति प्रश्नं प्रति गच्छामः। 22 प्रश्नः अस्ति, का आपस्तु बुद्धिदाति भवति? का आपस्तु, आपस्तु इत्युक्ते समस्या समये का बुद्धिदात्री भवति? विलासस्य, समुचितशिक्षा, मित्रमण्डली, एतासु कापि न। पश्यामः चेत् आपस्तु इत्युक्ते समस्या समये का बुद्धिदात्री भवति चेत् समुचितविकल्पः भवति एव समुचितशिक्षा। यदि भवन्तः सम्यक् रूपेण अधीतवन्तः तर्हि सः ज्ञानमेव अग्रिमसमये भवतां कृते किं भवति, समस्यासमये एव शिक्षाप्रदानं करोति। अतः समुचितविकल्पः अत्र किं भवति? का आपस्तु बुद्धिदात्री? समुचितशिक्षा एव। समुचितशिक्षा एव किं भवति, समस्यासमये ज्ञानप्रदानं करोति। परवर्ति प्रश्नं प्रति गच्छामः। शिक्षायाः सर्व उत्कृष्टम् उद्देश्यं किम्? शिक्षायाः सर्व उत्कृष्टम् उद्देश्यं किम् अस्ति? धनोपार्जनम्, उपाधिलाभः, सुनागरिकनिर्माणं, व्यवसायनिष्ठावर्धनम्। अत्रापि तद्वदेव पश्यन्ति चेत् समुचितविकल्पं भवति। शिक्षाक्षेत्रे सर्व उत्कृष्टम् उद्देश्यं भवति सुनागरिकनिर्माणं। शिक्षाद्वारा एकः उत्तमस्य नागरिकस्य निर्माणं भवेत्, उत्तमनागरिकस्य निर्माणं भवेत् इति प्रत्येकभारतीयस्य इच्छा भवति एव। केवलं भारतीय इति न, सर्वेषाम् इच्छा भवति। शिक्षाद्वारा उत्कृष्टं सर्वोत्कृष्टम् उद्देश्यं किम् अस्ति? एक सुनागरिकनिर्माणम् एव भवेत् इति सर्वेषामेव उद्देश्यं भवति। एतदपि NCF यदस्ति अस्माकं नेशनल् करिकुलम् फ्रेम्वर्क्, तत्रापि अयं विषयः अपि उल्लिखितः अस्ति एव। शिक्षा सर्वोत्कृष्टं नाम उद्देश्यं किं भवति? सुनागरिकनिर्माणमेव तस्य मुख्य उद्देश्यं भवति एव। परवर्ति प्रश्नः अस्ति, पाठ्यपुस्तके सर्वाधिकमुख्यप्रकाराः सन्ति। पाठ्यपुस्तकेषु कीदृशाः नाम प्रकाराः भवन्ति एव? श्रव्यं, दृश्यं, दृश्यश्रव्यम्, उपयुक्तं सर्वे। पाठ्यपुस्तके मुख्यरूपेण कीदृशाः विकल्पाः भवन्ति इत्युक्ते पाठ्यपुस्तके दृश्य उपकरणं भवति। एतदेकवारम् अवगच्छन्तु, पाठ्यपुस्तकं दृश्य उपकरणम् अस्ति, न तु दृश्यश्रव्यं। दृश्यश्रव्यं भवति दूरदर्शनं, मोबैल् फोन् अथवा लाप्टाप्, टिभि, एतत् सर्वं दृश्यश्रव्यं भवति। किन्तु पुस्तकं, पाठ्यपुस्तकम् एकं किम् अस्ति? दृश्य उपकरणम् अस्ति। अतः अत्र समुचितविकल्पं भवति पाठ्यपुस्तकं कीदृशम् उपकारः भवति? दृश्य उपकरणमेव भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। भवन्तपि प्रत्येकप्रश्नस्य उत्तराणि अपि अधोभागे लिखन्तु एव, तत्रापि लिखन्तु, अन्तिमे कियत् अङ्कान् प्राप्नुवन्ति तदपि सूचयन्तु। परवर्ति प्रश्नः अस्ति, निम्नलिखितेषु दृश्य उपकरणम् अस्ति, एतेषु चतुर्षु एकं दृश्य उपकरणं कः भवति? ग्रामोफोन्, चलच्चित्रं, टेप् रेकोर्डर्, फ्लेश् कार्ड् इति भवति। इत्युक्ते यत् कार्ड् भवति किल, तत्र सर्वे विषयाः भवन्ति, तत् कार्ड् इति वदति। पश्यामः चेत् समुचितम् उत्तरं भवति अत्र चतुर्थविकल्पः एव। यत् चार्ट् पेपर् अस्ति किल, फ्लेश् कार्ड् भवति, चार्ट् पेपर्, तदेव भवति एकं दृश्य उपकरणं। चलच्चित्रमस्ति दृश्यश्रव्योपकरणं, ग्रामोफोन् श्रव्योपकरणं, टेप् रेकर्डर् श्रव्योपकरणं। चलच्चित्रं दृश्य पुनश्च श्रव्य, अतः अयं विकल्पः अपि न भवति एव। यतो एतद् दृश्यश्रव्य अस्ति, अतः अयं विकल्पः अपि न भवति। अतः समुचितविकल्पः भवति अत्र फ्लेश् कार्ड् इति। परवर्ति प्रश्नं प्रति गच्छामः। 26 प्रश्नः अस्ति, शिक्षणे दृश्यसाधनानां सम्बन्धः भवति। शिक्षणेन सह, विद्यालयेन सह, ज्ञानेन्द्रियेण सह कोऽपि न। शिक्षणे दृश्यसाधनानां सम्पर्कः केन सह भवति? पश्यामः चेत् दृश्यम् इति अस्ति, पश्यामः चेत् सः ज्ञानेन्द्रियेण सह सम्पर्कः भवति। अतः शिक्षणेन सह सामग्रीणां सम्पर्कः केन सह भवति? ज्ञानेन्द्रियेण सह एव भवति एव। अतः एतद् विकल्पः सम्यक् भवति। तृतीयविकल्पः ज्ञानेन्द्रियेण सह इति समुचितविकल्पः भवति एव। शिक्षणेन सह इति ज्ञानेन्द्रियेण सह इति न भवति चेत् तत्र शिक्षणेन सह इति वक्तुं शक्नुमः, किन्तु यतोहि अत्र पश्यन्तु ज्ञानेन्द्रियेण सह इति विकल्पः अस्ति, अतः शिक्षणं दृश्यसाधनानां सम्बन्धः भवति ज्ञानेन्द्रियेण सह एव भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। प्रारम्भिकस्तरस्य छात्रः मुख्यरूपेण किं पठनम् इच्छति? लघुबालाः किम् अधिकाधिकं पठितुम् इच्छन्ति? नाटकम्, उपन्यासं, समाचारपत्रं, कथाम्। पश्यन्तु अत्र समीचीनम् उत्तरं भवति। प्रारम्भिकस्तरस्य एकः छात्रः सर्वदा कथां पठितुम् इच्छति। वयमपि यदा लघुबालाः आसन् तस्मिन् समये अस्मभ्यः किं रोचते आसीत् इत्युक्ते कथामेव। अतः समुचितविकल्पः भवति लघुबालाः सर्वदा कथां पठितुम् इच्छन्ति। अतः प्रारम्भिकस्तरस्य छात्राणां कृते सर्वदा कथा इत्यादिकम् एव वक्तव्यम्। समीचीनविकल्पः कथाम् इति भवति एव। परवर्ति प्रश्नमस्ति, संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वम् अस्ति। छात्राणां प्रगतेः ज्ञानम्, उद्देश्यानां प्राप्तिसहायकः, व्यक्तिगतमार्गदर्शने सहायकः, चतुर्थ सर्वे। पश्यामः चेत् तत्र समुचितविकल्पं भवति। संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वं कुत्र भवति? छात्राणां प्रगतेः ज्ञानार्थम् आवश्यकं भवति। एतत् सत्यं भवति एव। छात्राणां कियत् प्रगतिः एव तद् ज्ञातुमेव मूल्याङ्कनं नित्यन्तम् आवश्यकम् अस्ति। उद्देश्यानां प्राप्तिः, अस्माकं पाठनस्य यद् उद्देश्यमस्ति तद् पूर्णम् अभवत् अथवा न भवत् तद् ज्ञातुमपि आवश्यकं। व्यक्तिगतमार्गदर्शनमपि सहायकः भवति। अतः समुचितविकल्पः अत्र एते सर्वे इति भवति एव। संस्कृतभाषायाः मूल्याङ्कनस्य महत्त्वम् एतेषु सर्वेषु क्षेत्रेषु भवति। छात्राणां प्रगतेः ज्ञानं प्राप्तिनिमित्तम्, उद्देश्यानां पूर्णम् अभवत् अथवा न अभवत् तद् ज्ञातुमेव, पुनश्च व्यक्तिगतरूपेण मार्गदर्शयितुमपि आवश्यकं भवति। अतः मूल्याङ्कनं सर्वेषु क्षेत्रेषु आवश्यकं भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। वर्तमानसमये संस्कृतपरीक्षा आयोजिता भवति वस्तुनिष्ठरूपे, मौखिकरूपे, निबन्धात्मकरूपे सर्वे। पश्यामः चेत् समीचीनं विकल्पं भवति अत्र चतुर्थविकल्पः एव। वर्तमानसमये यदि वयं पश्यामः चेत् परीक्षासु वस्तुनिष्ठप्रश्नाः अनागच्छन्ति वा? भवन्तः इदानीं यत् परीक्षां लिखन्ति सा परीक्षा तु वस्तुनिष्ठपरीक्षा अस्ति। मौखिकरूपेण अपि इण्टर्व्यू अपि भवति, पुनश्च शल्लकपरीक्षा अपि अस्ति। अतः अयं विकल्पः अपि सम्भवति एव मौखिक इति। निबन्धात्मक 10 नाम 10 मार्क्स् प्रश्नम् आगच्छति, 25 मार्क्स् प्रश्नमपि आगच्छति। एतत् सर्वं निबन्धात्मकप्रश्नः अस्ति। अतः अयं विकल्पः अपि सम्यक् भवति। अतः समुचितविकल्पः अत्र किं भवति? एते सर्वे इति। वर्तमानसमये वयं संस्कृतपरीक्षा वस्तुनिष्ठप्रकारकं भवति, मौखिकं भवति, निबन्धात्मकं भवति। अतः समुचितविकल्पः भवति सर्वे इति। परवर्ति प्रश्नं प्रति गच्छामः। अन्तिमं प्रश्नमस्ति, संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति। अस्माकं संस्कृतशिक्षाप्रदानस्य प्रमुखम् उद्देश्यं किं भवेत्? रक्षात्मकं, ज्ञानात्मकं, सृजनात्मकम्, उपयुक्त सर्वे। पश्यामः चेत् समुचितविकल्पः अत्रापि तदेव भवति उपयुक्त सर्वे इति। यतो अस्माकं संस्कृतशिक्षणस्य उद्देश्यं रक्षात्मकं भवति। स्वस्य रक्षानिमित्तमपि ज्ञानस्य आवश्यकता अस्ति किल। ज्ञानात्मकमपि भवति, सृजनात्मकमपि भवति। अतः अत्रापि तद्वदेव समीचीनविकल्पः भवति उपयुक्त सर्वे इति। अस्माकं संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यं किं भवति? उपयुक्तं सर्वम् इति समुचितविकल्पः एव भवति एव। मित्राणि, एतद् अद्यतनसत्रमासीत् यत्र वयं खलु चर्चितवन्तः केचन अत्यन्त परीक्षोपयोगिप्रश्नानां विषये। भवन्तः।